ॐ गणानां त्वा गणपतिगुं भवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिस्सीदसाधनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुस्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ नमो भगवते रुद्राय। ॐ भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितैयदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ॐ शान्तिः शान्तिः शान्तिः। अधात पञ्चाङ्गुलधानान्यासपूर्वकं जपहोमार्चनाभिषेकविधिं या आख्यास्यामः। हरिः ॐ। ओङ्कारमन्तसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओङ्काराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ नमस्ते रुद्रमन्यव उतोतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। यात इषः शिवतमा शिवं बभूवते धनुः शिवाशरव्याया तवतया नो रुद्रमुडया। ॐ नमो भगवते रुद्राय। ॐ पूर्वमुखाय नमः पूर्वाङ्गरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ निधनपतये नमः। निधनपदान्तिकाय नमः। ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः हिरण्यलिङ्गाय नमः। सुवर्णाय नमः सुवर्णलिङ्गाय नमः। दिव्याय नमः दिव्यलिङ्गाय नमः। भवाय नमः भवलिङ्गाय नमः। सर्वाय नमः सर्वलिङ्गाय नमः। शिवाय नमः शिवलिङ्गाय नमः। ज्वलाय नमः ज्वललिङ्गाय नमः। आत्माय नमः आत्मलिङ्गाय नमः। परमाय नमः परमलिङ्गाय नमः। एतः सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रम्। ॐ नमो भगवते रुद्राय। ॐ दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ सिं अपयितु मृत्युरमृतन्न आगन्वैवस्वतो नो अभयं कृणोतु। पर्णं वनस्पतेरिवाविनश्यतागुं रयिः सचतान्नस्य श्रीपतिः। ॐ नमो भगवते रुद्राय। सिं पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ वां प्राणानां ग्रन्थिरशिरुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ नमो भगवते रुद्राय। वां उत्तराङ्गरुद्राय नमः। यत्र कुत्रस्थितं देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजये नित्यं यकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। ॐ नमो भगवते रुद्राय। ॐ ऊर्ध्वाङ्गरुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ
तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। संवर्ताग्नतटिप्रदीप्तकनकप्रस्पद्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुद्दितिलोलपिङ्गलजटाभारप्रबद्धोरगं वन्दे सद्दसुरासुरेन्द्रनमितं पूर्वं मुखं सूरिणः। ॐ नमो भगवते रुद्राय ॐ पूर्वमुखाय नमः। ॐ भूर्भुवस्सुवः ॐ अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। कालाभ्रभ्रपराञ्जनद्युतिनिपं यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणिप्रोद्गीर्णदंशाङ्कुरं सर्पप्रोतकपालसुक्तिसकलौ याकीर्णसच्चेखरं वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम्। ॐ नमो भगवते रुद्राय ॐ दक्षिणमुखाय नमः। ॐ भूर्भुवस्सुवः ॐ सिं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः। प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरपेणप्रभं भस्माभ्यक्तमनङ्गदेहदहनज्वालावलीलोचनं ब्रह्मेन्द्रादिमरुद्घनैस्तुतिपदैरभ्यच्युतं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणुर्मुखं पश्चिमम्। ॐ नमो भगवते रुद्राय ॐ पश्चिममुखाय नमः। ॐ भूर्भुवस्सुवः ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतधमनाय नमो मनोन्मनाय नमः। गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणलसः संसक्तकरुणोत्पलं निग्धं बिम्बराधरं प्रहसितं नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम्। ॐ नमो भगवते रुद्राय ॐ उत्तरमुखाय नमः। ॐ भूर्भुवस्सुवः ॐ यम् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। व्यक्ताव्यक्तगुणेतरं परतरं षट्त्रिंशतत्त्वात्मकं तस्मादुत्तमतत्त्वमक्षरमिति ध्येयं सदा योगिभिः। ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं खव्यापि तेजोमयम्। ॐ नमो भगवते रुद्राय ॐ ऊर्ध्वमुखाय नमः। पूर्वे पशुपतिः पातु दक्षिणे पातु शङ्करः पश्चिमे पातु विश्वेशो नीलकण्ठस्तदोत्तरे ऐशान्यां पातु मां सर्वोह्याग्नेय्यां पार्वतीपतिः नैऋत्यां पातु मां रुद्रो वायुव्यान्नीललोहितः ऊर्ध्वे त्रिलोचनः पातु अधरायां महेश्वरः एताभ्यो दशदिग्भ्यस्तु सर्वतः पातु शङ्करः नारुद्रो रुद्रमर्चयेतु न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं व्याख्यास्यामः। या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिषाकसीः शिखायै नमः। अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि तेषागुं सहस्रयोजने वधन्वानि तन्मसि शिरसे नमः। सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वदन्वानि तन्मसि ललाटाय नमः। अगुंसस्सुषद्वसुरन्तरिक्षसद्दोता वेदिशततिधिर्धिरो नसतु नुसद्वरसदुतसब्जोमसदब्जा गोचारुतजा अद्रिजारुतं बृहतु भृगोर्मध्याय नमः।
त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना नित्योर्मुक्षीयमामृतात् नेत्राभ्यां नमः नमस्रुत्याय च पथ्याय च नमः काट्याय च नेप्याय च नमः सोऽध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च कर्णाभ्यां नमः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो बधिर्हविष्मन्तो नमसा विधेमते नासिकाभ्यां नमः अवतत्यदनुस्त्वगुं सहस्राक्षशते शुधे निसृज्य शल्याणां मुखाशिवो नः सुमना भव मुखाय नमः नीलग्रीवासितिकण्ठाः सर्वा अधः क्षमाचराः तेषागुं सहस्रयोजने वदन्वानि तन्मसि कण्ठाय नमः नीलग्रीवासितिकण्ठादिवगुं रुद्रा उपसृताः तेषागुं सहस्रयोजने वदन्वानि तन्मसि उपकण्ठाय नमः नमस्ते अस्तुवायुधाय नातताय दृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने बाहुभ्यां नमः या ते हेतिर्मेडुष्टमहस्ते बभूवते धनुः तयास्मान् विस्वतस्त्वमयक्ष्मया परिभुजा उपबाहुभ्यां नमः परिनो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामगवद्भ्यस्तनुष्वमीड्वस्तोकाय तनयाय मणिबन्धाभ्यां नमः एतेद्दानि प्रसरन्तु सुकावन्तो निषङ्गिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि अस्ताभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः अङ्गुष्ठाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तर्जनीभ्यां नमः अघोरेभ्योऽघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः मध्यमाभ्यां नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् अनामिकाभ्यां नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो कनिष्ठिकाभ्यां नमः नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतय उमापतये पशुपतये नमो नमः करतलकरपृष्ठाभ्यां नमः नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो रुदकारेभ्यश्च वो नमः कक्षाभ्यां नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमः पार्श्वाभ्यां नमः विद्युं धनुक्कपर्धिनो विशल्यो बाणवागुं पुता अनेसन्नस्येशव आभुरस्य निषङ्घतिः जठराय नमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधारपृथिवीं ध्यामुते मां कस्मै देवाय हविषा विधेमां नाभ्यै नमः मीयुडिष्ठमसि वतमसि भो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहीं कट्यै नमः ये भूतानामधिपतयो विसिकाशक्कबद्धिनः तेषागुं सहस्रयोजने वधन्वानि तन्मसि गुह्याय नमः ये अन्नेषु व्यध्यन्ति पात्रेषु पिबतो जनानो तेषागुं सहस्रयोजने वदन्वानि तन्मसि अण्डाभ्यां नमः सचिराजात वेद अक्षरं परमं पदं वेदानागुं शिर उत्तमं जातवेदसे शिरसि माता ब्रह्मभूर्भुवस्सु वरो अपानाय नमः मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधे पितरं मोतमातरं प्रियामाणस्तनुवो रुद्ररीरिषः ऊरुभ्यां नमः
एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवततधन्वा पिनाकहस्तकृत्तिवासाः जानुभ्या नमः सगं सृष्टसि सोमपा बाहुषुद्ध्योर्ध्वधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारदेन रक्षोहामित्रागुम् अपभागमानः जङ्गाभ्या नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यतो सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु वल्पाभ्या नमः एवहां पतिरक्षय ऐलवृदा योयुधः तेषागुं सहस्रयोजने वधन्वानि तन्मसि पादाभ्या नमः अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको अहीगुश्च सर्वाञ्जम्बयन् सर्वाश्च यातु धान्यः कवचाय नमः नमो भिल्मिने च कवचने च नमस्कृताय शुश्रुतसेनाय च उपकवचाय नमः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करं नमः नेत्रत्रयाय वौषटो प्रमुञ्च धन्वनस्त्वमुभयोरात्मयोज्यां याश्च ते हस्तैषवपराता भगवो वप अस्त्राय पटो यजेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि इति दिग्बन्धः ॐ नमो भगवते रुद्रायेति नमस्कारान्यसेतु ॐ मूर्ध्न्ये नमः नं नासिकायै नमः ॐ ललाटाय नमः भं मुखाय नमः गं कण्ठाय नमः वं हृदयाय नमः तें दक्षिणहस्ताय नमः रुं वामहस्ताय नमः द्रां नाभ्यै नमः यं पादाभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः पादाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रबदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ऊर्भ्यां नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः हृदयाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् मुखाय नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो मूर्ध्न्ये नमः अस्य श्रीहंसगायत्री प्रसादसिद्ध्यर्थे विष्णुर्विष्णुविष्णुः अस्य श्रीहंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमात्मा देवता अव्यक्तगायत्री छन्दः हंसगायत्री प्रसादसिद्ध्यर्थे हंसगायत्री जपे विनियोगः हंसाम् अङ्गुष्ठाभ्या नमः हंसीं तज्जनेभ्या नमः हंसो मध्यमाभ्या नमः हंसैम् अनामिकाभ्य नमः हंसौं कनिष्ठिकाभ्य नमः हंसः करतलकरपृष्ठाभ्या नमः हंसां हृदयाय नमः हंसीं शिरसे स्वाहा हंसौं शिखायै वषटो हंसैं कवचाय हंसौं नेत्रत्रयाय वौषटो हंसहस्त्राय पटो ॐ भूर्भुवस्सुवरोमिति दिग्बन्धः गमागमस्तं गमनादिशून्यं चिद्रूपदीपं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्तन्नमामि हंसं परमात्मरूपं देहो देवालयप्रोक्तो जीवो देवः सनातनः त्यजेदज्ञानर्माल्यं ज्ञानर्माल्यं सोऽहं भावेन पूजयेत् त्यजेदज्ञानर्माल्यं सोऽहं भावेन पूजयेत् हंसः परमहंसः सोऽहं हंसः हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् हंसाय विद्महे परमहंसाय धीमहि
तन्नो हंस प्रचोदयात् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंस हंसेति यो ब्रूयादहंसो नाम सदाशिवः एवं न्यासविधिं कृत्वा तपः सम्पुटमारभेत् ॐ भूर्भुवः स्वः ॐ त्रातारमिन्द्रपवितारमिन्द्रगं हवे हवे सुहवगुं सूरमिन्द्रम् उवेणुचक्रं पुरोहोतमिन्द्रग्स्वस्ति नो भगवादात्विन्द्रः ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे इन्द्राय नमः ॐ भूर्भुवः स्वः ॐ नं त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयासि श्रेष्ठाः यजिष्ठो वह्नितमसो सुशानो विश्वाद्वेषागुंसि प्रममुग्ध्यस्मत् ॐ नमो भगवते रुद्राय नम ॐ आग्नेयदिग्भागे अग्नये नमः ॐ भूर्भुवः स्वः ॐ सुगन्धपन्तामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषाय यामाम् ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे यमाय नमः ॐ भूर्भुवः स्वः ॐ भं असुन्वन्तमयजमानमित्यस्तेन स्येत्यान्तस्करस्यान्वेषीम् अन्यमस्मदिश्च सातयित्या नमो देवि निरृते तुभ्यमस्तु ॐ नमो भगवते रुद्राय भं ॐ निरृतदिग्भागे निरृतये नमः ॐ भूर्भुवः स्वः ॐ गं तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविर्भिः अहेडमानो वरुणे हवोदृशगुं समान आयुप्रमोषीः ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे वरुणाय नमः ॐ भूर्भुवः स्वः ॐ वं आनो नियुध्यस्यतिनीभिरध्वरं सहस्रणीभिरुपयाहि यज्ञं वायो अस्मिन् हविषि मादयस्व योऽयं पादस्वस्तिभिः सदा नः ॐ नमो भगवते रुद्राय वं ॐ वायवदिग्भागे वायवे नमः ॐ भूर्भुवः स्वः ॐ ते वयगुं सोमव्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो असीमहीं इन्द्राणी देवी सुभगा सुपत्नी ॐ नमो भगवते रुद्राय ते ॐ उत्तरदिग्भागे कुबेराय नमः ॐ भूर्भुवः स्वः ॐ रुं तमीश आनञ्जगतस्तस्तु शस्पतिं धियञ्जिन्वमवसे होमये वयं पूषाणो यदा वेदसामसद्रुधे रक्षिता पायुरदब्धस्वस्तये ॐ नमो भगवते रुद्राय रुं ॐ ईशान्यदिग्भागे ईशानाय नमः ॐ भूर्भुवः स्वः ॐ ध्राम् अस्मे रुद्रामेहना पर्वतासो उत्तरहत्ये परहूतौ सजोषाः यः संसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्मान् अवन्तु देवाः ॐ नमो भगवते रुद्राय द्राम् ॐ ऊर्ध्वदिग्भागे आकाशाय नमः ॐ भूर्भुवः स्वः ॐ यं स्योना पृथिवीपवान् वृक्षरा निवेशनीं यच्चानः शर्मसप्रदाः ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पृथिव्यै नमः ॐ भूर्भुवः स्वः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्रातारमिन्द्रपवितारमिन्द्रगं हवे हवे सुहवगुं सूरमिन्द्रम् उवेणुचक्रं पुरोहोतमिन्द्रग्स्वस्ति नो मघवादात्विन्द्रः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे लाडस्थाने रुद्राय नमः ॐ भूर्भुवः स्वः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य येढो वयासि श्रेष्ठाः यजिष्ठो वह्नितमसो सुशानो विश्वाद्वेषागुंसि प्रममुग्ध्यस्मत् नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च
ॐ नमो भगवते रुद्राय नम ॐ आग्नेयदिग्भागे नेत्रस्थाने अग्नये नमः ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च सुगन्धः पन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषाय जामा नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे कर्णस्थाने यमाय नमः ॐ भूर्भुवस्सुवः ॐ भं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषी अन्यमस्मदिच्छसातयित्या नमो देवि निरुते तुभ्यमस्तु नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविर्भिः विष्णुर्विष्णुः बं ॐ निरुतदिग्भागे मुखस्थाने निरुतये नमः ॐ भूर्भुवस्सुवः ॐ घं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तत्त्वायामि ब्रह्मणा बन्धमानस्तदा स आस्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोद्धृशगुं समान आयुप्रमोषीः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे बाहुस्थाने वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च आनो नियद्भिस्सतिनीभिरध्वरं सहस्रनेभिरुपयाहि यज्ञं वायो अस्मिन् हविषि मादयस्व योऽयं पात स्वस्तिभिः सदा नः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय वं ॐ वायव्यदिग्भागे नासिकास्थाने वायवे नमः ॐ भूर्भुवस्सुवः ॐ तें नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च वयगुं सोमव्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो अशीमहि इन्द्राणी देवी सुभगा सुपत्नी नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे जठरस्थाने कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ ऋं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तमीश आनञ्जगतस्तस्तु षष्पतिं धियञ्जन्मवसे होमये वयं पूषा नो यदा वेदसामसदृधे रक्षिता पायुरदब्धस्वस्तये नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ ईशानदिग्भागे नाभिस्थाने ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्रां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अस्मे रुद्रामेहना पर्वतासो पुत्रहत्यै परहूतौ शशोषाः यस्यंसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय द्रां ॐ ऊर्ध्वदिग्भागे मूर्धस्थाने आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं
नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च स्योनापृथिविभवा वृक्षरा निवेशनीं यच्चानः शर्मसप्रदाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय यं ॐ अधो दिग्भागे पादस्थाने पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ अं विभूरसि प्रवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहि गुंसीः ॐ नमो भगवते रुद्राय अं ॐ शिखास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ आं वह्निरसि हव्यवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहि गुंसीः ॐ नमो भगवते रुद्राय आं ॐ शिरसि स्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ इं स्वात्रोषि प्रचेता रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहि गुंसीः ॐ नमो भगवते रुद्राय इं ॐ मूर्ध्निस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ईं तुदोषि विश्ववेदा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहि गुंसीः ॐ नमो भगवते रुद्राय ईं ॐ ललाटस्थाने इन्द्ररुद्राय नमः ॐ भूर्भुवस्सुवः ॐ शिखशिखवी रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ नेत्रस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अङ्गारिरसिबम्बारी रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ कर्णस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऋं अवस्युरसितुपस्वान् रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ मुखस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ॐ चन्द्यूरसि मार्जालीयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों कण्ठस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऋं सम्राडसिकृचानो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ बाहुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ॐ परिषद्योचिपमानो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ हृदयस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ यें प्रतक्वासि नमस्वान् रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहि गुंसीः ॐ नमो भगवते रुद्राय यें ॐ नाभिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऐं असंवृष्टोऽसि हव्यसूदो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहि गुंसीः ॐ नमो भगवते रुद्राय ऐं ॐ कटिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ मृतधामासि सुवज्योति रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ ऊरुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ब्रह्मज्योतिरसि सुवर्धामा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ वृजानुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अजो ओस्येकपात् रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ जङ्गास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अहिरसि बुध्नयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहि गुंसीः ॐ नमो भगवते रुद्राय ॐ पादस्थाने रुद्राय नमः त्वगस्तिगतैः सर्वपापैः प्रमुच्यते सर्वभूतेष्वपराजितो भवति ततो भूतप्रेतपिशाचबद्धब्रह्मराक्षसयक्षयमदूतशाकिनी डाकिनी अग्निसर्पस्वापदं
शत्रुतस्करज्वराद्युपद्रवजोपघाताः सर्वे ज्वलन्तं पश्यन्तु मां रक्षन्तु यजमानं रक्षन्तु सहकुटुम्बानां रक्षन्तु सर्वान् महाजनान् रक्षन्तु मनोज्योतिर्जुषदामाज्यं विच्छिन्नै यज्ञगुं समिमं ददातु या इष्टावससो निमुचश्चताः सन्दधामि हविषा घृतेन गुह्याहि नमः अभोद्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुषासं यः हुवा इव प्रभयामुज्जिहाना प्रभानवस्य स्रतेनाकमच्च नाभ्यै नमः अग्निर्मोड्डा दिवक्ककुत्पतिपृथिव्या अयम् अपागुं रेतागुं सिजिन्वती हृदयाय नमः मूर्धानन्दिवो अरतिं पृथिव्या वै ईश्वानरमृताय जातमग्निं कविगुं सम्राजमदिधिं जनानामासन्नापात्रं जनयन्त देवाः कण्ठाय नमः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्तां पुरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः मुखाय नमः जातवेदा यदि वा पावकोऽसि वैश्वानरो यदि वा वैद्युतोऽसि सम्प्रजाभ्यो यजमानाय लोकम् ऊर्जं पुष्ट्यं दददभ्याववस्वा शिरसे नमः ब्रह्मा आत्मन् वदसृजतां तदकामयतां समात्मना पद्येति आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै दशमगुं हूतप्रत्यशृणोतु सदशहूतो भवतु दशहूतो ह वै नामैषः तं वा एतं दशहूतगुं सन्तं दशहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै सप्तमगुं हूतप्रत्यशृणोतु स सप्तहूतो भवतु सप्तहूतो ह वै नामैषः तं वा एतगुं सप्तहूतगुं सन्तं सप्तहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै षष्ठगुं हूतप्रत्यशृणोतु स षड्ढूतो भवतु षड्ढूतो ह वै नामैषः तं वा एतगुं षड्ढूतगुं सन्तं षड्ढूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै पञ्चमगुं हूतप्रत्यशृणोतु स पञ्चभूतो भवतु पञ्चभूतो ह वै नामैषः तं वा एतं पञ्चहूतगुं सन्तं पञ्चहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै चतुर्दगुं हूतप्रत्यशृणोतु स चतुर्हूतो भवतु चतुर्हूतो ह वै नामैषः तं वा एतं चतुर्हूतगुं सन्तं चतुर्हूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः तमब्रवीत् त्वं वै मे नेदिष्टगुं हूतप्रत्यस्रौषीः त्वयैनानाख्यातारयति तस्मान्नुहैनागुश्चतुर्हूतारयित्याशिक्षते तस्माशुश्रूषपुत्रानागुं हृद्यतमः नेदिष्ठो हृद्यतमः नेदिष्ठो ब्रह्मणो भवति एवं वेद आत्मने नमः येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्त्रायते सप्तहोता तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यः संहितमनुसयन्ति प्राणस्तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माण्यपशो मनीषिणो यज्ञे कृण्वन्ति विदधेषु धीराः यदपूर्वै यक्षमन्तः प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यत्प्रज्ञानमुदचेतो द्वयश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरुते किञ्चन कर्म क्रियते तन्मे मनस्सिव सङ्कल्पमस्तु सुषारतिरस्वानि वयन्मनुष्यान्ने नीयते भीषुभिर्वाजिन इव
हृत्प्रतिष्ठं यदजिरञ्जिविष्टं तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् प्रशस्सामययोगं स यस्मिन् प्रतिष्ठारदनाभाविभाराः यस्मिग्गश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यदत्तषष्ठं त्रिशतगुं सुवीरैर्यज्ञस्य गुह्यन्नवनवमाय्यं दशपञ्चत्रिगुंशतैर्यत्परं च तन्मे मनः शिवसङ्कल्पमस्तु यज्जाग्रतो दूरमुदैति दैवं तद् सुप्तस्य तदैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन द्यौ पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यतो सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु एकाशदशशतं च सहस्रं चायुतं च नुयुतं च प्रयुतं चाद्भुतं च यद्भुतं च तन्मे मनः शिवसङ्कल्पमस्तु ये पञ्चदशशतगुं सहस्रमयुतं यद्भुतं च ते अग्नितित्येष्टकाष्टगुं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु यस्त्यैतं धीरा पुनन्ति कवयो ब्रह्माणमेतं त्वा वृणुतमिन्दुम् यस्तैतं धीरा पुनन्ति कवयो ब्रह्माणमेतं त्वा वृणुतमिन्दुम् स्थावरं जङ्गमं यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव यत्पराश्चैव यत्परं यत्परात् परतो ज्ञेयस्तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरो ब्रह्मा तत्परात् परतो हरिः तत्परात् परतो दीचस्तन्मे मनः शिवसङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुस्सामादर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रयतप्रणवः यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रयतप्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोविर्जुष्टं धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकं इव बन्धना मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरावासं हिमवद्गिरिकन्यकां नीलकण्ठं त्रिनेत्रं च तन्मे मनः शिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तवृत्तं विश्वतो हस्तवत विश्वतस्पातु सम्बाहुभ्यान्नमतिसम्पतत्रैर्द्या वा पृथिवी जनयन् देव एकस्तन्मे मनः शिवसङ्कल्पमस्तु चतुरो वेदानधीत सर्वशास्त्रमयं विदुः इतिहासपुराणां तन्मे मनः शिवसङ्कल्पमस्तु मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिचः वीरान्मानो रुद्रभावितो वधीर्हविष्मन्तो नमसा विधेमते तन्मे मनः शिवसङ्कल्पमस्तु मानो महान्तमुतमानो अर्भकं मानवक्षन्तमुतमानवक्षितं मानो वधे पितरं मोतमातरं प्रिया मानस्तनुवो रुद्ररेशस्तन्मे मनः शिवसङ्कल्पमस्तु
ऋतकं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनःशिवसङ्कल्पमस्तु तद्रुद्राय प्रचेतसे मेढष्ठमाय तव्यसे ओचेमचन्तमगुं हृदे सर्वो ह्येषरुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनःशिवसङ्कल्पमस्तु ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुषो वेन आवह सबुध्नया उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विवस्तन्मे मनःशिवसङ्कल्पमस्तु यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनःशिवसङ्कल्पमस्तु य आत्मदा बलदा यस्य विश्व उपासते पशितै यस्य देवाः यस्य छायामतै यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनःशिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनःशिवसङ्कल्पमस्तु दन्तद्वारान्धुराधर्षा नित्यपुष्टाङ्करीषिणीं ईश्वरीगुं सर्वभूतानां तामियोपह्वये श्रियं तन्मे मनःशिवसङ्कल्पमस्तु नमकञ्चमकञ्चैव पुरुषशोक्तञ्च यद्विदुः महादेवञ्च तत्तुल्यं तन्मे मनःशिवसङ्कल्पमस्तु ययदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनःशिवसङ्कल्पमस्तु ॐ नमो भगवते रुद्राय आशुश्रुशानो ॐ नमो भगवते रुद्राय शिवसङ्कल्पगुं हृदयाय नमः सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् स ऊर्ध्वं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष ये वेदगुं सर्वं यद्भूतै यच्च भव्यम् उतामृतत्तस्येषाणः यदन्नेनातिरोहते एतावानस्य महिमाम् अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वपदयत्पुरुषः पादोऽस्येह भवात्मनः ततो विस्वङ्ग्यक्रामतो शासनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यरिष्यतां पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वतां वसन्तो अस्यासीदाज्यं ग्रीष्मयुध्वस्य रद्धविः सप्तास्यासन् परिदयः त्रिसप्तसमिधः कृताः यज्ञं तन्वानाः देवा यज्ञं तन्वानाः अबद्धन् पुरुषं पशुं तैयज्ञं वरेषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्मादिज्ञाः सर्वहुतः संहृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायुव्यानु आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः ऋषः सामानि जज्ञिरे छन्दागुं च जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्त एके चोभयादतः गावो जज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं यददुः कथिताभ्यकल्पयन् मुखं किमस्य कौ बाहू आवूरूपाधावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य यद्वैस्यः पद्यागं सोत्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णाध्यौ समवर्तत तद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता प्रस्ताध्यमुदा जहार
चक्रप्रविद्वान् पदिशस्ततस्रहां तमेवं विद्वानमृतः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानस्तशन्ते यत्र पूर्वे साध्याः सन्ति देवाः ॐ नमो भगवते रुद्राय पुरुषोक्तगुं शिरसे स्वाहा अद्य सम्भूतपृथिव्यैरसाच्च विश्वकर्मणः संवर्तताधीं तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतः भवति नान्यः पन्था विद्यते यनायां प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमोर्चाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे रेश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिन्व्यात्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणाम् ॐ नमो भगवते रुद्राय उत्तरनारायणपुंसिखायै वषटो ॐ आशुस्सुशानो वृषभो न युग्नो घनः क्षोभनसर्षणीनां संक्रन्दनो निमिष एकवीरस्य तगुंसेन अजयः साकमिन्द्रः संक्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुश्यवनेन दृष्णुना तदिन्द्रेण जयतसः सहद्वैयुधो नरैषुहस्तेन वृष्णां सैषुहस्तैः सनिसङ्गिविर्वसैः सृग्गुःषष्टा सयुध इन्द्रो घनेन सगं सृशसि सोपा बाहुषद्योर्ध्वधन्वा प्रतिहिता विरस्ता बृहस्पते परिदीयारदेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन्सेना प्रमृणो युधा जयन्नस्माकमेध्यवितारधानां गोत्रविदं गोविदं वज्रबाहुं जयन्तमज्ञप्रमुणन्तमोजसां यमगुं स जाता अणुवीरयद्वमिन्द्रगुं सकायोऽनुसगुं रवद्भं बलविज्ञायस्तविरप्रवीरः सहस्वान् वाजी सहमानवुग्रह अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्रदमातिष्ठगोवितो अभिगोत्राणि सहसा गाहमानो दायो वीरश्च तमन्युरिन्द्रः दुश्चवनपृतनाषाढयुध्योऽस्माकगुंसेना अवतु प्रयुस्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञपुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञादित्यानां मरुतागुं शब्दवुग्रं महामनसां भुवनच्चवानां घोषो देवानां जयतामुदस्तात् अस्माकमिन्द्रः समृतेषु द्वसे स्वस्माकय्या इषवस्ता जयन्तु अस्माकं वीरे उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु अस्माकं वीरा उत्तरे भवत्वस्मानुदेवा अवताहवेषु उद्दर्शयमगवन्नायुधान्यस्तत्त्वनां मामकानां महागुंसीम् उद्वृत्रहन् वाजिनानुद्रधानां जयतामेतु घोषः उपप्रेतजयता नरस्थिरा वस्सन्तु बाहवः इन्द्रो वस्यर्म यच्चत्वना दृश्या यदा सदा अवसृष्टा परापतशरव्ये ब्रह्मसगुंसिता गच्छामित्रान् प्रविशमैषान् कञ्चनोश्चः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् पुरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वा मनुमदन्तु देवाः यत्र बाणा सम्पतन्ति कुमारा विसिका इव इन्द्रो नस्तत्र वृत्रः विश्वः शर्म यच्छतु असुरा न जयन्तदप्रतिरदस्या प्रतिरदत्वं यदप्रतिरदं द्वितीयो होतान् वाहा प्रत्येव तेन यजमानो भ्रातृव्यां जयत्यदो
अनभिजितमेवाभिजयति दशत्यं भवति दशा अक्षरा विराड् विराजेमौ लोकौ विधृता वनयोर्लोकयोर्विधृत्या अदयोर्दशा अक्षरा विराडन्नं विराड् विराज्येवान्नाद्ये प्रतितिष्ठत्यस दिव वा अन्तरिक्षमन्तरिक्षमिवाग्निद्रमाग्निद्रे। ओं नमो भगवते रुद्राय आशुस्सुषाणो अप्रतिरधं कवचायम् प्रतिपूरुषमेककपाला निर्वपत्येकमतिरिक्तय्यावन्तो गृह्यास्म्यम् प्रतिपूरुषमेककपाला निर्वपत्येकमतिरिक्तय्यावन्तो गृह्यास्मस्तेभ्यः कमकरं पशूनागुं शर्मासि शर्म यजमानस्य शर्म मे यच्चैक एव रुद्रो न द्वितीयायतस्थ आकुस्ते रुद्रपशुस्तञ्जुषत्वेषते रुद्रभागः सहस्राम्बिकया तञ्जुषस्वभेषजङ्गवेश्वाय पुरुषाय भेषज मधो अस्मभ्यं भेषजगुं सुभेषजय्यदासतीं सुगम्मेषाय मेष्या अपा आम्बरुद्रमदिमहीं मह्यवदेवं त्रयम्बकं यदा न श्रेयसक्करद्यदानो वस्य सक्करद्यदानः पशुपतक्करद्यदानो विवसाय जातु त्रयम्बकैजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु एष ते रुद्रभागस्तञ्जुजस्वतेन वसेन परो मोजवतो ते ह्यवततधन्वा पिनाकहस्तकृत्तिवासा प्रतिपूरुषमेककपाला निर्वपतिं जाता एव प्रजा रुद्रान्निरवधयते एकमतिरिक्तं जनिष्यमाना एव प्रजा रुद्रान्निरवधयते एककपाला भवन्ति एकधैव रुद्रन्निरवधयते नाभिकारयति यदभिकारयेतु अन्तरवचारुणगुं रुद्रं कुर्यातु एकोल्मुखेन यन्ति तद्धि रुद्रस्य भागधेयम् इमान् दिशयन्ति एषा वै रुद्रस्य दिकुं स्वायामेव दिशि रुद्रं निर्वदयते रुद्रो वा अपसुकाया आहुत्यै नातिष्ठताम् असौ ते पशुरिति निर्दिशेद्भ्यन्दिश्यातु यमेव द्वेष्ठीं तमस्मै पशुन्निर्दिशति यदि न द्विष्यातु आकुस्ते पशुरिति ब्रूयातु न ग्राम्यान् पशून् हिनस्ति नारण्यानुं चतुष्पथे जुहोति एष वा अग्निना षड्भीषो नाम अग्निवत्येव जुहोति मध्यमेन वर्णेन जुहोति ऋग्वेषाम् अदो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रं निर्वदयते एष ते रुद्रभागः सहस्रस्याम्बिकयेत्याह शरद्वा अस्याम्बिका स्वसाम् तया वा एष हिनस्तिं यगुं हिनस्तिं तयैवैनगुं सहसमयतिं भेषजङ्गवयित्याहां यावन्त एव ग्राम्या पशवः तेभ्यो भेषजं करोति अपाम्बरुद्रमदिमहीत्याहाम् आशिषमेवैतामास आस्ते त्रयम्बकैजामह इत्याहां मृत्योर्मुक्षीयमामृतादिति वा वै तदाहाम् उत्किरन्तीं भगस्य लीप्सन्ते मूते कृत्वा सजन्ति यदा जनय्यते वसङ्करोति तादृगे वदतु एष ते रुद्रभाग इत्याह निरवत्यै अप्रतिक्षमायन्तीम् अपः परिषिञ्चतीं रुद्रस्यान्तरहित्यै प्रवायेते एस्मान् लोकाच्यवन्तीं ये त्रयम्बकैश्चरन्तीम् आदित्यं चरुं पुनरेत्य निर्वपतिं यं वा अदितिः अस्यामेव प्रतितिष्ठन्तीम् ओं नमो भगवते रुद्राय प्रतिपूरुषं बिभ्राडिति नेत्रत्रयाय वौषटु त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुं सिद्धो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्यासि शङ्गयस्त्वं पूषा विदतः पाशिमुत्मनाम् आवो राजानमद्वरस्य रुद्रगुं होतारगुं सत्ययजगुं रोदस्योः अग्निं पुरातनयत्नो रचित्ताद्धिरन्यरूपमवसे कृणुध्वम् अग्निर्होता निशसादाय जीयानुपस्ते मातुः सुरभावुलोके
युवा कविपुरनिष्ठर्ता वा दत्ता कृष्णीनामुतमध्ययुद्धः साध्वीमकद्देववीतिन्नो अद्य यज्ञस्य जिह्वामविदामगुह्याम् स आयुराघासुरभिर्वसानो भद्रामकद्देवहूतिन्नो अद्याम् अक्रन्ददग्निस्तनयन्निवद्योः क्षामारेरिहद्विरुदः समञ्जन्नम् अक्रन्ददग्निस्तनयन्निवद्योः क्षामारेरिहद्विरुदः समञ्जन्नम् सद्यो जज्ञानो विद्यो अख्यता रोदसी भानुना भात्यन्तः त्वे वसूनि पूर्वनीकहोतर्दोषावस्तोरेरिरे यज्ञियासः क्षामेव विश्वा भुवनानि यस्मिन् सगुं सौभगानि ददिरे पावके तुभ्यन्त अङ्गिरस्तमविश्वा सुक्षितय पृथको अग्ने कामाय ये मिरे अस्यामतं काममग्ने तवोत्यस्यामरयुगुं सैव सुवीरम् अस्यामवाजमपि वाजयन्तोऽस्यामद्युम्नमजराजरन्ते श्रेष्ठय्यविष्ठभारताग्ने अद्युमन्तमाभरां वसो पुरुस्पृहगुं रयिं सस्वितानस्तन्यतो रोचनस्था अजरेभिर्नाणदद्भिर्यविष्टः यः पावकपुरुतमपुरूनि प्रदोन्यग्निरनुयाति बर्वन्नो आयुष्टे विश्वतो धयदम् आयुष्टे विश्वतो धददयमग्निर्वरेण्यः पुनस्ते प्राण आयति परायक्ष्मगुं सुभामिते आयुर्द अग्ने हविषोषुषाणो घृतप्रतीको घृतयो निरेधिं घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमपि रक्षितादिमम् तस्मै ते प्रतिहर्यते जातवेदो विचर्षणे अग्ने जनामि सुष्टितिम् देवस्परिप्रथमं यज्ञे अग्निरस्मद्वितीयं परिजातवेदाहं तृतीयमप्सुर्मणा अजस्रमिन्दाणयेनञ्जरते स्वाधीं शुचिपावकवन्द्योऽग्ने बृहद्भिरोचसे त्वं घृतेभिराहुतः दृशानो रुक्मवर्यावद्यौ दुर्दर्शमायुश्रियेरुषाणः अग्निरमृतो अभवद्वयोभिर्यदेनन्द्यौरयनयः सुरेताः आयदिशे नृपतिं तेज आनुःशुचिरेतो निषक्तं ध्यौरभीके अग्निस्यद्दमणवद्यै युवानग्स्वादियञ्जनयः सोदयच्च स तेजीयसा मनसा त्वोतवतशिक्षस्वपत्यस्य शिक्षोः अग्ने रायोनृतमस्य प्रभूतौ भूयामते सुष्ठुतयश्च वस्वः अग्ने सहन्तमामरद्युम्नस्य प्रासहारयिं विश्वायच्छर्षणीरभ्यासा वाजेषु सा सहतु तमग्ने पृतना सहगुं रयुगुं सहस्व आभरां त्वगुं हि सत्यो अद्भुतो दाता वाजस्य गोमतः उक्षान्नाय वशान्नाय सोमपृष्ठाय वेधसे सोमैर्विधेयमाग्नये वद्माहि सूनो अस्यद्मसद्वा चक्रे अग्निर्जनुषाज्यमान्नम् सत्वन्नवोर्जशनवोर्जन्धाराजेवजेरवृक्षेक्ष्यन्तः अग्न आयोगुंसि पवस आशुवोर्जमिसञ्चनः आरे भादस्वदुच्छुनाम् अग्ने पवस्वस्वप अस्मे वच्चस्सु वीर्यं ददत्पोषगुं रयिं मगीम् अग्ने पावकरोचिषा मन्द्रया देवजिह्वया आदेवान् वक्षि यक्षिषां सनपावकदीदिवोऽग्ने देवागुम् इह वहाम् उपयज्ञगुं हविश्चनः अग्निः शुचिर्वम् अग्निः शुचिव्रततमः शुचिर्विप्रः शुचिकविः शुचिरोचत आहुतः उदग्ने सुषयस्तव शुक्रां व्राजन्तयेरते तव ज्योतिगुस्यक्षयः त्वमग्ने रुद्रो असुरो महोदिवः त्वगुं सद्दो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्यासि सङ्गयः त्वं पूषा विदतपाशिरुत्पणाम् देवा देवेषु श्रयध्वं प्रथमा द्वितीयेषु श्रयध्वं द्वितीयास्तृतीयेषु श्रयध्वं तृतीया चतुर्देषु श्रयध्वं चतुर्धा पञ्चमेषु श्रयध्वं पञ्चमा षष्ठेषु श्रयध्वं षष्ठा सप्तमेषु श्रयध्वं सप्तमा अष्टमेषु श्रयध्वं
अष्टमा नवमे सुश्रेद्धं नवमा दशमे सुश्रेद्धं दशमा एकादशे सुश्रेद्धं एकादशा द्वादशे सुश्रेद्धं द्वादशास्त्रयोदशे सुश्रेद्धं त्रयोदशा चतुर्दशे सुश्रेद्धं चतुर्दशा पञ्चदशे सुश्रेद्धं पञ्चदशा षोडशे सुश्रेद्धं षोडशा सप्तदशे सुश्रेद्धं सप्तदशा अष्टादशे सुश्रेद्धं अष्टादशा एकान्नविगुंसे सुश्रेद्धं एकान्नविगुंसा विगुंसे सुश्रेद्धं विगुंसा एकविगुंसे सुश्रेद्धं एकविगुंसा द्वाविगुंसे सुश्रेद्धं द्वाविगुंसास्त्रयोविगुंसे सुश्रेद्धं त्रयोविगुंसाश्चतुर्विगुंसे सुश्रेद्धं चतुर्विगुंसा पञ्चविगुंसे सुश्रेद्धं पञ्चविगुंसा षड्विगुंसे सुश्रेद्धं षड्विगुंसा सप्तविगुंसे सुश्रेद्धं सप्तविगुंसा अष्टाविगुंसे सुश्रेद्धं अष्टाविगुंसा एकान्नत्रिगुंसे सुश्रेद्धं एकान्नत्रिगुंसास्त्रिगुंसे सुश्रेद्धं त्रिगुंसा एकत्रिगुंसे सुश्रेद्धं एकत्रिगुंसा द्वास्त्रिगुंसे सुश्रेद्धं द्वात्रिगुंसास्त्रयस्त्रिगुंसे सुश्रेद्धं देवास्त्रिरेकादशास्त्रिस्त्रयस्त्रिगुंसाहम् उत्तरे भवताम् उत्तरवर्त्मानमुत्तरसत्त्वानः यत्कामैदं जुहोमि तन्मे समृध्यताम् वयुग्स्यामपतयोरयीनाम् ॐ भूर्भुवस्व स्वाहा ॐ नमो भगवते रुद्राय त्वमग्ने शतरुद्रेयम् इति अस्त्राय पटो ॐ भूर्भुवस्वरो दिग्बन्धः ॐ हंसस्सुषिषद्वसुरन्तरिक्षसद्दोता वेदिशदतिर्धुरो न सतु नुसद्वरसदृतसब्जोमसदब्जा गोजारुतजा अद्रिजारुतं बृहतु प्रतद्विष्णुस्तवते वीर्यायां भृगो न भीमः कुचरो गिरिष्ठाः यस्योरुषस्त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वाम् त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु तस्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठं सर्वधातमं तुरम्भगस्य धीमहि विष्णुर्योनिं कल्पयतु त्वष्टारूपाणि पिगुंसतु आशिञ्चतु प्रजापतिः धाता गद्भं ददातु ते हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेमां पुरसा नमः ॐ यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेमां शिरसा नमः ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुषो वेन आवह सबुद्ध्निया उपमा अश्च विष्ठाः सतश्च योनिमशतश्च विवहां दृष्ट्या नमः ॐ महिद्यौ पृथिवी च न यमै यज्ञं मिमिक्षतां पिपृतान्नो भरीमभिः मनसा नमः ॐ उपश्वासय पृथिवीमुतध्यां पुरुत्रा ते मणुतां विष्टितं जगतो सदुन्दुभे सजोरिन्द्रेण देवैर्दूराद्दवीयो अपसेदशत्रूणुं वचसा नमः ॐ अग्नेनय सुपदाराये अस्मान् विश्वानि देववयुनानि विद्वान् योद्युस्मज्जुहुराणमेनो भूयिष्ठान्ते नमभुक्तिं विधेमां पद्भ्या नमः ॐ याते अग्ने रुद्रयातनोस्तया नः पाहि तस्या आस्ते स्वाहा याते अग्ने यासया रजासया हरासया तनुर्वर्षिष्टा गह्वरेष्टोऽग्रं वचो अपावदिं त्वेषं वचो अपावदेवं स्वाहा कराभ्य नमः ॐ यमै यमः प्रस्तरमाहि सेदाङ्गिरोभिप्युत्रुभिः संविधानः आत्वा मन्त्र आकवशस्तावहं त्वेनाराजन् हविषा मादयस्व कर्णाभ्या नमः वरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां कर्णाभ्यां प्रणामोऽष्टाङ्ग उच्यते ॐ शान्तिः शान्तिः शान्तिः।